Lesson 19, Sadhanapada, Technique number 4, Kriya Yoga. तपस्वाध्याये तपस्वाध्याये ईश्वरप्रणिधानानि ईश्वरप्रणिधानानि क्रियायोगः क्रियायोगः अविद्यास्मिता अविद्यास्मिता रागद्वेषा रागद्वेषा अभिनिवेशाः अभिनिवेशाः पञ्चक्लेशाः पञ्चक्लेशाः अविद्याक्षेत्र अविद्याक्षेत्र उत्तरेषाम् उत्तरेषां प्रसुप्ततनु प्रसुप्ततनु विच्छिन्नोदाराणाम् विच्छिन्नोदाराणाम् अनित्याशुचि अनित्याशुचि दुःखानात्मसु दुःखानात्मसु नित्यशुचि नित्यशुचि सुखात्मा सुखात्मा ख्यातिरविद्या ख्यातिरविद्या दृग्दर्शन दृग्दर्शन शक्त्योरेकात्मा शक्त्योरेकात्मा देवास्मिता देवास्मिता सुखानुशयी सुखानुशयी रागः रागः दुःखानुशयी दुःखानुशयी द्वेषः द्वेषः स्वरसवाही स्वरसवाही विदुषोऽपि विदुषोऽपि तथारूढो तथारूढो अभिनिवेशः अभिनिवेशः।